श्रीसिद्धिविनायकाय नमः। अथ श्री चन्द्राष्टोत्तरशतनाम स्तोत्र। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः
निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः
एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः
निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः
एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्वरक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः
निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत्कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृद्भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः
एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतम्। श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत् कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृत् भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाशसमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतम्। श्रीचन्द्रदेवार्पणमस्तु। श्रीमान् शशधरश्चन्द्रो ताराधीशो निशाकरः सुधानिधिः सदाराध्यः सत्पतिः साधुपूजितः जितेन्द्रियो जगद्योनिः ज्योतिश्चक्रप्रवर्तकः विकर्तनानुजो वीरो विश्वेशो विदुषां पतिः दोषाकरो दुष्टदूरः पुष्टिमान् शिष्टपालकः अष्टमूर्तिप्रियोऽनन्त कष्टदारुकुठारकः स्वप्रकाशः प्रकाशात्मा द्युचरो देवभोजनः कलाधरः कालहेतुः कामकृत् कामदायकः मृत्युसंहारको मर्त्यो नित्यानुष्ठानदायकः क्षपाकरः क्षीणपापः क्षयवृद्धिसमन्वितः जैवात्रिकः शुचिशुभ्रो जयी जयफलप्रदः सुधामयः सुरस्वामी भक्तानामिष्टदायकः भुक्तिदो मुक्तिदो भद्रो भक्तदारिद्र्यभञ्जकः सामगानप्रियः सर्व रक्षकः सागरोद्भवः भयान्तकृत् भक्तिगम्यो भवबन्धविमोचकः जगत्प्रकाशकिरणो जगदानन्दकारणः
निःसपत्नो निराहारो निर्विकारो निरामयः भूच्छायाच्छादितो भव्यो भुवनप्रतिपालकः सकलार्तिहरः सौम्य जनकः साधुवन्दितः सर्वागमज्ञः सर्वज्ञो शनकादिमुनिस्तुतः सितच्छत्रध्वजोपेतः सीताङ्गो सीतभूषणः श्वेतमाल्याम्बरधरः श्वेतगन्धानुलेपनः दशाश्वरथसंरूढो दण्डपाणिः धनुर्धरः कुन्दपुष्पोज्ज्वलाकारो नयनाब्जसमुद्भवः आत्रेयगोत्रजोऽत्यन्त विनयः प्रियदायकः करुणारससम्पूर्णः कर्कटप्रभुरव्ययः चतुरस्रासनारूढश्चतुरो दिव्यवाहनः विवस्वन्मण्डलाग्नेय वासो वसुसमृद्धिदः महेश्वरः प्रियो दान्त्यो मेरुगोत्रप्रदक्षिणः ग्रहमण्डलमध्यस्थो ग्रसितार्को ग्रहाधिपः द्विजराजो द्युतिलको द्विभुजो द्विजपूजितः औदुम्बरनगावास उदारो रोहिणीपतिः नित्योदयो मुनिस्तुत्यो नित्यानन्दफलप्रदः सकलाह्लादनकरो पलाससमिधप्रियः एवं नक्षत्रनाथस्य नाम्नाम् अष्टोत्तरं शतं श्रीचन्द्रदेवार्पणमस्तु।